व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशविप्लावयन्माम् आविर्भूयाद्दनग्महिमा मानसे वागधीशात्। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। पूर्वदिने तत्र नपुंसकमानपुंसकेनैकवचनास्यान्यतरस्याम् इति सूत्रस्य व्याख्यानं सञ्जातमासीत्। अद्य प्रथमं सूत्रं वर्तते पिता मात्रा, यस्य व्याख्यानमध्ये पूर्वं भवति। अत्र एतत्सूत्रस्य कः अर्थः? तत्र सिद्धान्तकौमुद्यां तत्र वृत्तिरस्ति मात्रा सहोक्तौ पिता वा शिष्यते। माता च पिता च इति पितरौ माता पितरौ। अर्थात यत्र मातृशब्दस्यापि व्यवहारः पितृशब्दस्यापि व्यवहारः। इयं माता अयं च पिता, माता च पिता च इत्येव स्वरूपं जायते। तस्मिन् समये तत्र पिता शिष्यते, मातुः मातृशब्दस्य च लोपः भवति। तेन द्वितीयविवक्षायां पितरौ इति रूपं निष्पद्यते। पक्षे तत्र द्वन्द्वः भवति, तेन माता पितरौ इति प्रयोगः निष्पद्यते। यदा एकशेषः तथा विभक्त्युत्पत्तेः प्रागेव अत्र एकशेषः भवति, अनन्तरं विभक्तिः तेन पितरौ इति सिद्ध्यते। यदा च न एकशेषः तदा पूर्वं विभक्त्युत्पत्तिः अनन्तरं द्वन्द्वः तदाश्रितकार्याणि च भवन्ति इति एषा पद्धतिः। एवमेव द्वितीयं सूत्रं वर्तते श्वशुरः श्वश्रुवा। श्वश्रुवा सहोक्तौ श्वशुरो वा शिष्यते। अत्र सर्वत्र तल्लक्षणश्चेदेव विशेषः यथा पूर्वम् अस्माभिः उक्तम् आसीत् यत् वृद्धियूना तल्लक्षणश्चेदेव विशेषः इति सूत्रात् तल्लक्षणश्चेदेव विशेषः इत्यस्य अनुवृत्तिः एतेषु समेष्वपि सूत्रेषु भवति। फलतः अत्रापि स्वस्रा सह उक्तौ स्वसुरः शब्दः शिष्यते। अत्र शब्दकृत विशेषः भवति तदैव। एवं रूपेण एतेषु स्थलेषु अत्र एकशेष विधानाय एतत्सूत्रद्वयम् अत्र उक्तं वर्तते। अत्र भाष्यस्य स्वरूप विवेचनात् पूर्वम् एतदपि वक्तव्यं भवति यत् वैकल्पिकप्रवृत्तिः अनयोः सूत्रयोः कथं वर्तते। अत्र नपुंसकमानपुंसकेनैकवचनास्यान्यतरस्याम् इति सूत्रात् अत्र अन्यतरस्याम् इति सूत्रस्य अनुवृत्तिर्भवति। फलतः पिता मात्रा इति सूत्रं, श्वशुरः श्वश्रुवा इति सूत्रं च विकल्पेनैव एकशेषस्य
विधानं कुर्वता। एवं तादृशः अत्र विचारः कृतः वर्तते। भाष्यकारः अत्र अयमेव तत्र तस्य विचारः भवति, या इममेव विचारयति पूर्वं यत् एतत् सूत्रम् आवश्यकं, सूत्रद्वयम् आवश्यकं न वा। यतोहि अत्र मातृशब्दः स्त्रीलिङ्गः, पितृशब्दः पुल्लिङ्गः, एवमेव श्वशुरशब्दः पुल्लिङ्गः, श्वश्रूशब्दः स्त्रीलिङ्गः। अत्र पुमान् स्त्रिया इति सूत्रेणैव एकशेषः स्यात्, अतः एतत् सूत्रम् आवश्यकम्, एतत् सूत्रद्वयम् आवश्यकं नास्ति इति वक्तुं शक्यते इति धिया भाष्यकारः आशङ्कते किमर्थम् इदम् उच्यते न पुमान् स्त्रिया इत्येव सिद्धम्। एवं रूपेण अत्र प्रश्नः भवति। यतोहि अत्र किमर्थम् इति विषये कैयटः विचारयति। वृत्तिविषये भ्रात्रादिशब्दानां स्वस्रादिष्वपि वृत्त्या सिद्धः एकशेषः इति मत्वा प्रश्नः। अर्थात् भ्रातृपुत्रौ स्वस्त्रीदुहितृभ्याम् इत्यत्र भ्रातृपुत्रौ इत्यत्र स्वस्त्रीदुहितृ इत्यत्र एकशेषः भवति। तत्र एकशेषस्य सत्त्वात् अत्र वैरूप्यस्य सद्भावेपि एकशेषः भवति। तथैव अत्रापि वैरूप्यस्य सद्भावेपि अत्र एकशेषः पुमान् स्त्रिया इति सूत्रेण अत्र स्यादेव। फलतः अत्र एतत् सूत्रस्य आवश्यकता नास्ति। यद्यपि स्वरूपाणाम् विशेष वियुक्तो इति स्वरूपाणाम् एव एकशेषः भवति, स्वरूपाणाम् इत्यस्यापि अनुवृत्तिः पुमान् स्त्रिया इति सूत्रे भवति। तेन भ्रातृपुत्रो इत्यत्र स्वस्त्रीदुहितृभ्याम् इत्यत्र यथा एकशेषः विरूपाणामपि भवति, तथैव अत्रापि पिता मात्रा इति सूत्रेण विहितः यः एकशेषः, श्वशुरा श्वश्रा वा इत्यनेन विहितः यः एकशेषः, अत्र सर्वत्र पुमान् स्त्रिया इति सूत्रेणैव कार्यं स्यात्। एतत् सूत्रद्वयम् आवश्यकं नास्ति इति प्रतिपादनं वर्तते। भाष्यकारः एतत् समाधानमपि वदति। किञ्च तत् समाधानं भ्रातृपुत्रपितृश्वशुराणां कारणात् द्रव्ये शब्दनिवेशः। भ्रातृपुत्रपितृश्वशुराणाम् अत्र यद्यपि स्वस्त्रीदुहितृशब्दानाम् उल्लेखो न विहितः वर्तते, भ्रातृपुत्रपितृश्वशुराणाम् इति उल्लेखः वर्तते। तेन समेषां ग्रहणं कथं स्यात्? अत्र उच्यते अत्र त्रयाणामपि सूत्राणां यदाद्यं पदं तदेव गृहीत्वा अत्र एतद्वार्तिकं प्रवर्तितं वर्तते। भ्रातृपुत्रौ स्वस्त्रीदुहितृभ्याम् इत्यत्र भ्रातृपुत्रौ इति आद्यं पदं, पिता मात्रा इत्यत्र पिता इति आद्यं पदं, श्वशुरः श्वश्रा इति श्वशुरः आद्यं पदम् इति कृत्वा एतेषां त्रयाणामपि ग्रहणं विधाय भ्रातृपुत्रपितृश्वशुराणां कारणात् द्रव्ये शब्दनिवेशः। तात्पर्यम् एतस्य वार्तिकस्य किं वर्तते? भ्रातृपुत्रपितृश्वशुराणां कारणात् द्रव्ये शब्दनिवेशः। कारणात् इत्यस्य किं तात्पर्यम्? प्रवृत्तिनिमित्तभेदात्। अत्र भ्रातृशब्दस्य भ्रातृप्रयोगः, पुत्रशब्दस्य पुत्रे प्रयोगः, एवं स्वश्रीशब्दस्य स्वसरि प्रयोगः, दुहितृशब्दस्य दुहितरि प्रयोगः, एवमेव पितृशब्दस्य पितरि
मातृशब्द से मातरि, श्वशुर शब्द से श्वशुरे, श्वश्री शब्द से श्वश्रु शब्द से तत्र श्वश्रौ श्वश्री प्रयोगः भवति। एवं कारणाद्रव्ये अतएव एतस्य व्याख्यानं कयिता विदधाति भिन्नं च प्रवृत्तिनिमित्तं भ्रातृशब्दस्य श्वश्रीशब्दस्य च भ्रातृशब्देन न स्वसुः अभिधानं प्राप्नोति। लोके तावत् व्यवहाराय शब्दाः प्रयुज्यन्ते, तेन यस्य शब्दस्य यस्मिन् अर्थे शक्तिः वर्तते तेन शब्दस्य लोके तस्यैव अर्थस्य बोधः भवति। भिन्न शब्दस्य भिन्नार्थे प्रवृत्तिर्न भवितुमर्हति इति लोके तथा दृश्यते। यथा लोके तथा शास्त्रेपि कश्चन व्यवहारः भवति इति कृत्वा समेषामपि शब्दानां तत्तद्द्रव्ये तद्ग्रहणाय बोधनाय च तस्य शब्दस्य प्रयोगः दृश्यते। भ्रातृशब्दस्य तत्र भ्रातरि एव शक्तिः वर्तते, स्वश्री शब्दस्य स्वश्री अर्थे शक्तिः वर्तते। एवं सर्वेषु शब्देषु विषये तथा इति दर्शने अतएव अत्र कारणात् द्रव्य कारणात् प्रवृत्तिर्भेदात् द्रव्ये द्रव्यात् व्यक्ति विशेषे द्रव्यं व्यक्तिः तद्व्यक्तौ तस्य शब्दस्य भिन्न भिन्नतया प्रयोगः भवति। कस्मिंश्चित् व्यक्तौ भ्रातृशब्दस्य कस्मिंश्चित् व्यक्तौ पुत्रशब्दस्य कस्मिंश्चित् व्यक्तौ कस्याश्चित् व्यक्तौ तत्र स्वश्रीशब्दस्य कस्याश्चित् व्यक्तौ पितृशब्दस्य एवमेव पितृशब्दस्य मातृशब्दस्य श्वशुरशब्दस्य श्वश्रुशब्दस्य प्रयोगः दृश्यते। तो प्रत्येकं द्रव्यं भवति तत्र समूहरूपेण कदाचित् न भवति। फलतः यदा एतेषां पृथक् पृथक् द्रव्य विषये प्रयोगः दृश्यते, फलतः एकेन शब्देन से अपरस्य अर्थस्य बोधः तत्र किमपि साधनं विना न भवितुमर्हति। तच्छाधनं किं भवति? एकशेष विधायकं शास्त्रं, तेनैव तथा बोधः भवितुमर्हति। फलतः एतत् सूत्रम् आवश्यकं जायते। अधुना भाष्यकारः एतेषां त्रयाणामपि सूत्राणां विषये भ्रातृपुत्री श्वशुरधेतृभ्यां पिता मात्रा श्वशुरः श्वश्रुरः एतेषां त्रयाणामपि सूत्राणां प्रत्याख्यान विषये कामपि चर्चां विदधाति भाष्यकारः। भ्रातृपुत्र पितृश्वशुराणां कारणात् द्रव्ये शब्दनिवेशः इति चेत् तुल्यकारणत्वात् सिद्धम्। किं तात्पर्यम्? अत्र भ्रातृशब्दस्य पुत्रशब्दस्य पितृशब्दस्य श्वशुरशब्दस्य स्वश्रीशब्दस्य द्वित्रिशब्दस्य च तथा तत्र व्युत्पत्त्या तथा प्रयोग विषये चिन्तनं वर्तते। तद्यथा भ्राता कः भवति? बिभर्ति इति भ्राता। तो भरणं यत् कार्यं यथा भ्रात्रा क्रियते तथैव स्वस्रापि भवितुमर्हति। कदाचित् ज्येष्ठा या स्वसा भवति, सापि स्वकीयं भ्रातरं भगिनीं वा पालयति, तर्हि भ्रातृत्व गुणः अत्रापि तिष्ठति स्वशर्यपि। फलतः यथा भ्रातृशब्दस्य प्रयोगः भ्रातरि भवति तथैव स्वशर्यपि भवतु।
एवमेव पिता कः भवति ने पुत्रः यः पुनाति प्रीणाति वा सः पुत्रः पुनाति पुनाति अस्मान् लोकात् तारयति पुन्नां नरकात् तारयति इति पुत्रः प्रीणाति स्निह्यति सः पुत्रः तर्हि एते धर्माः यथा पुत्रे वर्तन्ते तथैव दुहितरि अपि भवन्ति दुहिता अपि प्रीणाति दुहिता अपि तत्र पुनाति फलतः यथा तत्र पुत्र शब्दस्य प्रयोगः दुहितरे अपि भवितुमर्हति यथा पुत्रे भवति एकः एव धर्मः एवमेव पिता कः भवति यः पापाति पालयति इति पिता तथैव मातापि पालयति पुत्रं पुत्रीं वा तो तत्रापि पालकत्वरूपधर्मः यथा पितरि तथैव मातरि वर्तते तेनैव कार्यं स्यात् एवं श्वशुरशब्दः आशु आप्तव्यः इति श्वशुरः शु पूर्वक अश आप्तौ इति धातोः अत्र शावशे राप्तौ इति उणादिसूत्रेण उरन् प्रत्यये कृते सति श्वशुर शब्दः निष्पद्यते अतएव शु इत्यस्य अर्थः भवति आशु शीघ्रम् अश्यते प्राप्यते शीघ्रं प्राप्यते यतो श्वशुरोऽपि पितृतुल्यः भवति पत्नी कारणात् सह पितृरूपेण प्राप्यते शीघ्रं प्राप्यते तदर्थं कश्चन अन्यः यत्नः न भवति इति कृत्वा आशु आप्तव्यत्वरूपधर्मः यथा श्वशुरे भवति तथैव श्वश्रुवि श्वश्रवपि तत्र स्वश्रुवि अपि भवति इति कृत्वा उभयत्रापि सामान्यस्य धर्मस्य सत्त्वात् अत्र स्वयमेव एकशेषः भवितुमर्हति तदर्थं सूत्रस्य आवश्यकता नास्ति इति एतस्य तात्पर्यम् दर्शनं वै हेतुः अत्र एतस्मिन् विषये आक्षेपः भवतु नाम व्युत्पत्तिदृष्ट्या भवता अयं विचारः साधितः यत् व्युत्पत्तिधर्मस्य उभयत्र सत्त्वात् दुहितृविषयेऽपि पुत्रशब्दस्य प्रयोगः स्यात् स्वस्त्रीविषयेऽपि भ्रातृशब्दस्य प्रयोगः स्यात् मातृविषये पितृशब्दस्य प्रयोगः स्यात् एवमेव श्वश्रुविषयेऽपि श्वशुरः इति शब्दस्य प्रयोगः स्यात् तदर्थम् एतस्य सूत्रस्य आवश्यकता नास्ति इति भवतः कथनं वर्तते तत्रापि विचारणीयम् किं विचारणीयं भवति लोके शब्द प्रयोग विषये तत्र व्यवहारः एव नियामकः भवति चेत् लोके तथा तेन शब्देन तस्य अर्थ विशेषस्य ग्रहणं भवति तदा सः शब्दः तस्मिन् अर्थे प्रयुज्यते यदा न भवति तदा न प्रयुज्यते एवं दृश्यते लोके फलतः अत्र स्वसरि भ्रातृशब्दस्य प्रयोगो दृश्यते वा किम् दर्शनं वै हेतुः इत्यनेन आक्षेपति भाष्यकारः
नैष श्वसरि भ्रातृशब्दो दृश्यते। तथैव पुत्रे दुहितृशब्दस्य प्रयोगः न दृश्यते। एवमेव मातरि पितृशब्दस्य प्रयोगः न दृश्यते। श्वश्रुवी श्वशुरशब्दस्य प्रयोगः न दृश्यते। यदा नैव दृश्यते तथैव तेन शब्देन तेषां ग्रहणं कथं भवितुमर्हति। एतस्य विषये वक्ति दर्शनं हेतुरिति चेत् तुल्यं। दर्शनं हेतु इति चेत् तुल्यम् एतद् भवति। स्वसरि अपि भ्रातृशब्दो दृश्यतां तुल्यो हि कारणम्। तत्र एतस्य आक्षेपस्य उत्तरं ददाति प्रत्याख्यानवादी। सः कथयति येन कारणेन अर्थविशेषे भ्रातृशब्दस्य प्रयोगः भवति तेनैव कारणेन दुहितृशब्दस्य प्रयोगो भवतु। तुल्यस्य स्वरूपस्य तत्र सत्त्वात् तथैव येन कारणेन पितृशब्दस्य प्रयोगः तस्यैव कारणस्य तत्र सत्त्वात् मातृशब्दस्य प्रयोगो भवतु। एवमेव तत्र पुत्रविषये स्वस्त्री विषये तत्र पुत्रशब्दस्य प्रयोगः, श्वश्रुविषये श्वशुरशब्दस्य प्रयोगः भवतु अथवा श्वशुरविषये श्वश्रुशब्दस्य प्रयोगो भवतु तुल्यस्य स्वरूपस्य सत्त्वात्। तेन किं यतोहि तत्र तस्य शब्दस्य अर्थविशेषे प्रयोगे नियामकः कः। यश्च नियामकः हेतुः तत्र वर्तते स हेतुः अत्रापि वर्तते। यतोहि पितृशब्दस्य प्रयोगः कः कुत्र भवति। यः पालयति रक्षति तस्य कृते तत्र पितृशब्दस्य प्रयोगः। तथैव स एव धर्मः मातरिति विद्यते अर्थात् मातृविषये पितृशब्दस्य प्रयोगो न भवति। तदा उच्यते न वै एष लोके समप्रत्ययः न हि लोके भ्राता आनीयताम् इत्युक्ते स्वसा आनीयते। तात्पर्यं किम्। व्यवहारे यस्य स्थितिः तथा भवति। केवलं तथा भूतस्य धर्मस्य तत्र सत्त्वात् क्रियायाः सत्त्वात् तत्शब्दस्य प्रयोगः तत्र न भवति इत्यर्थः। व्यवहारः तथा भवति। समप्रत्यय समः तुल्यः प्रत्ययः व्यवहारः इति समप्रत्ययः। न वै एष लोके समप्रत्ययः अर्थात् तत्र भ्रातृ दुहितृ विषये समानः व्यवहारः लोके न भवति इत्यर्थः। एवमेव तत्र पुत्र दुहितृ विषये समानः व्यवहारः न भवति। यतोहि भिन्न तत्र या तत्र व्यक्ति विशेषे पुत्र शब्दस्य प्रयोगः व्यक्ति विशेषे दुहितृ शब्दस्य प्रयोगः लोके विद्यते व्यवहारः दृश्यते। एतस्मिन् विषये उच्यते भवतु नाम तथा व्यवहारः भवति तद्विषयं च एतद् द्रष्टव्यम्। यत् स्वसरि भ्रातृत्वं किं विषयम् एकशेषु विषयम्। तात्पर्यं किम्। यदा तत्र व्यवहारे तथा प्रयोगो न भवति तथा प्रयोगो भवेत् एतदर्थमेव एतत् सूत्रं वर्तते। एतत् सूत्रं कथयति यदा उभयोः कथनं भवति तत्र भ्रातृ स्वस्त्री मध्ये भ्रातृशब्दः शिष्यते। पुत्र दुहितृ विषये पुत्र शब्दः शिष्यते। पितृमातृ विषये पितृशब्दः शिष्यते। श्वशुर श्वश्रु विषये श्वशुरः शिष्यते। एतदर्थमेव एतानि सूत्राणि कथितानि सन्ति। एतस्य विषये कैयटः व्याख्याति आरब्धे एकशेषे अवश्यं भ्रातृशब्देन स्वशा विधेयः। यदा एकशेषस्य आरम्भः क्रियते तदा सूत्रस्य यथा विधानं भवति तेन अवशिष्टः यः भ्रातृशब्दः सः स्वस्य श्वश्रुः अपि बोधकः भवति। एवमेव अवशिष्टः यः पुत्रशब्दः सः दुहितुरपि बोधकः भवति। एवमेव पितृशब्दः
पितरौ इत्यत्र पितृमात्रोः उभयोः अपि बोधकः भवति। एवं अवशिष्टः श्वशुर शब्दः श्वशुर श्वश्रोः उभयोः अपि बोधकः भवति। एक शेषे सति आरब्धे एक शेषे अवश्यं भ्रातृशब्देन स्वसा विधेय, अन्यथा एक शेषारम्भः अनर्थकस्य। एवं अनारब्धेपि एक शेष नित्या शब्दार्थ संबंध संविवक्षायामेव भ्रातृशब्द स्वसुरा विधायक। यद्यपि यदा तत्र एक शेषः नैव आरभ्यते तदा किं स्यात्? तदा उच्यते शब्दार्थ संबंधो नित्यः। सह विवक्षायां सत्यां तत्र भ्रातृस्वश्री मध्ये भ्रातुः शिष्टः यः भ्रातृशब्दः सः तत्र श्वशुरपि बोधकः भवति। एवं पुत्र दुहितृ विषये सह विवक्षायां सत्याम् अवशिष्टः पुत्र शब्दः दुहितुः बोधकः भवति। एवमेव तत्र एक शेष तत्र यदा एक शेषः नारभ्यते तदापि नित्यत्वात् शब्दार्थ संबंध संविवक्षायामेव भ्रातृशब्दः स्वसुः अभिधायकः भविष्यति। न हि अविद्यमान संबंध शक्ति शास्त्रेण नियम्यते। यतो हि शक्तौ सत्यामेव संबंधे सत्येव शक्ति वाच्यवाचक भाव यः संबंधः यदा भवति तदैव तस्य शब्दस्य तस्मिन् अर्थे शक्ति स्वीक्रियते इति तत्र शास्त्रं कथयति। अनविधानाच्च भ्रातृपुत्र शब्दयोः स्वश्रीदुहितृभ्यां द्वन्द्वाभावः। अत्र द्वन्द्वः न भवति। कथं? तथा भूतस्य प्रयोगस्य अदर्शनात्। अतएव अत्र द्वन्द्वाभावः अनविधानात्। किन्तु पिता मात्रा श्वशुरः श्वश्रुरा इति सूत्रद्वयं विकल्पेनैव एक शेष विधानं कुर्वतः अस्मात् हेतोः अत्र वाक्यमपि भवति, तत्र समासोऽपि भवति, द्वन्द्वसमासोऽपि भवति, एक शेषोऽपि भवति। एवं अयं विचारः अत्र प्रयुक्तः वर्तते। अत्र पुनः अपि आक्षेपः भवति युक्तं पुनः नियत विषयाः नाम शब्दाः स्युः। शब्दाः तत्तदर्थ विषये नियताः सन्ति, तेन स्वयमेव तत्र बोधः स्यात्। तदर्थम् एक शेषः नारम्भणीयः। किम् इति पक्षः उच्यते बाढम्, अर्थात् अवश्यमेव तथा भवति। अन्यत्रापि तद्विषय दर्शनात् भाष्यकारः भवति अन्यत्रापि नियत विषयाः शब्दाः दृश्यन्ते। अर्थात तेन शब्देन तस्यैव अर्थविशेषस्य बोधकः भवति। समानार्थ कोऽपि शब्दः तत्र समान विषयेऽपि अर्थे तत्र भिन्नस्य शब्दस्य प्रयोगः दृश्यते। कथं? यथा समाने रक्ते वर्णे तत्र गौः लोहितः इत्युच्यते, अश्वः शोणः इत्युच्यते। समाने रक्ते वर्णे गौर्लोहितः इति भवति, अश्वः शोणः इति भवति। समाने च काले वर्णे गौः कृष्णः इति भवति, अश्वो हेमः इति भवति। अत्र भाष्यकारेण कृष्णवर्णस्य कृते काल इति शब्दस्य प्रयोगं कृतवान्। समाने च काले वर्णे एवं प्रयोगः वर्तते। काले वर्णे अर्थात कृष्णे वर्णे। अतएव अत्र यतो हि कृष्ण शब्दस्य गौः कृष्ण इत्यत्र कृष्ण शब्दस्य प्रयोगः कृतः वर्तते, अतएव सामान्यः कृष्णवर्ण वाचकः अन्यः काल शब्दः अत्र प्रयुक्तो वर्तते। समाने च काले वर्णे गौः कृष्णः इति भवति, अश्वः हेम इति कथ्यते। अर्थात तत्र कृष्णस्य अश्वस्य कृते कृष्णः अश्वः ऐसे एवं शब्दः न प्रयुज्यते, अपितु हेमः अश्वः इति प्रयुज्यते। एवमेव समाने च शुक्ले वर्णे गौः श्वेतः इत्युच्यते, अश्वः कर्कः इत्युच्यते। एवमेव अत्रापि तथैव। अर्थात यद्यपि अत्र
भ्रातृशब्दः स्वस्त्रीशब्दः एकस्यैव अर्थविशेषस्य बोधकौ भवतः, तथापि भ्रातृविषये भ्रातृशब्दस्य प्रयोगः, स्वस्त्रीविषये स्वस्त्रीशब्दस्य प्रयोगः, एवमेव पुत्रविषये पुत्रशब्दस्य प्रयोगः, दुहितृविषये दुहितृशब्दस्य प्रयोगः, तथैव पिता मात्रा श्वशुरः श्वश्रव इत्यस्य विषये बोध्यम्। स विवक्षायां सत्यां तत्र भ्रातृशब्दस्य प्रयोगः भवति, पुत्रशब्दस्य प्रयोगः भवति, पितृशब्दस्य प्रयोगः भवति, श्वशुरशब्दस्य प्रयोगः भवति। एवं रीत्या एतानि सूत्राणि प्रत्याख्यातानि भवन्ति इति प्रतीयते। किन्तु शक्ति नियामकः सर्वथा लोकः समर्थः न भवति। एतदर्थमेव शास्त्रं युज्यते। किमर्थम्? लोकस्तावत् तत्र सर्वस्य शास्त्रस्य कृते चेत् प्रमाणं स्यात् तर्हि शास्त्रमेव अनर्थकं स्यात्। लोकसिद्धस्य विषयस्यैव शास्त्रं तस्य नियमनं विदधाति। एतेषु शब्देषु तदर्थेषु प्रयोगेषु प्राप्तेषु तत्र एतस्मिन् अर्थविषये अयं शब्दः प्रयोक्तव्यः, अयं शब्दः प्रयोक्तव्यः, अयं शब्दः प्रयोक्तव्यः, एतस्य निर्धारणम्, एतस्य व्यवस्थापनं शास्त्रं विदधाति। फलतः अत्रापि एकशेष तत्र सह विवक्षायां श्वशुरः शब्दः एव तस्य अर्थस्य अविधायकः भवति इति केवलं लोकेनैव साधयितुं शक्यते इति कृत्वा तदर्थम् एतत् शास्त्रं भ्रातृपितृ स्वस्त्रीभ्यां पिता मात्रा श्वशुरः स्वस्रा एतानि सर्वाणि सूत्राणि आवश्यकानि भवन्ति। यद्यपि तत्पक्षमादाय तथा प्रत्याख्यानम् एतेषां भवितुमर्हति यथा भगवता भाष्यकारेण प्रतिपादितं, तथापि सर्वथा लोकस्य तत्र नियमितस्य अभावात् निरंकुशाः लोकाः इत्यपि भवति। कस्यचित् शब्दस्य कस्मिन् अर्थे प्रयोगः भवति। भाष्यकारेण प्रतिपादितं तत्र शौतिर्गतिकर्मा कम्बोजेषु विकारेषु तत्र एनम् आर्याः भाषन्ते। एकः एव शब्दः भिन्ने भिन्ने तत्र देशे तदर्थ विशेषे प्रयुक्तः वर्तते। तो सर्वेषां शब्दानां तथा प्रयोगाभिधानं नियमनं शास्त्रं विना तत्र सम्यक्तया न भवितुमर्हति इति कृत्वा एतच्छास्त्रम् आवश्यकं भवति। अग्रे सूत्रं वर्तते त्यदादीनि सर्वैर्नित्यम्। त्यदादीनि सर्वैर्नित्यम् इत्यस्य सूत्रस्य किं तात्पर्यम्? त्यदादीनि शब्दस्वरूपाणि सर्वैः सह वचने तत्र नित्यं शिष्यन्ते। अर्थात यत्र सर्वादि शब्दोपि वर्तते, सर्वादि गणपटिकः शब्दोपि वर्तते, अन्येपि शब्दः वर्तते। यदा तत्र प्रयोगः भवति स च देवदत्तश्च। अत्र एतस्मिन् विषये कस्य शेषः भवति? इदं सूत्रं कथयति तत्र त्यदादि नाम एक शेषः भवति। तत्र त्यदादि शिष्यते, सः इति शिष्यते। तो स च देवदत्तस्य इति तौ, यश्च देवदत्तस्य इति यौ। एवं रूपः प्रयोगः एतस्य सूत्रस्य वर्तते। अत्र त्यदादीनि सर्वैः इत्येव सूत्रं भवतु। नित्यमिति किमर्थम् अत्र प्रयुक्तं वर्तते? अत्र नित्यं वर्तते नपुंसकमनपुंसकेनैकवच्चासन्यतरस्याम् इति सूत्रात् यत् उत्तरसूत्रेषु अन्यतरस्याम् इत्यस्य अनुवृत्तिर्भवति सा अनुवृत्तिः एतस्मिन् सूत्रे मा भूत्। अर्थात एतत् सूत्र नित्यं कार्यं कुर्यात् इति कृत्वा अत्र नित्यम् इति पदं वर्तते इति तात्पर्यम्। अपि च एवं भवति यत्र उभौ अपि शब्दौ
त्यदादिगण पठितौ भवतः तदा कस्य शेषः स्यात् तदा उच्यते त्यदादीनां मिथा यत् यत् परं तत् शिष्यते यत् परं भवति तत् शिष्यते यथा स च यश्च इति यौ यश्च कश्च इति कौ एवं रूपेण तदादि विषये एक शेष विधान विषय अत्र कथितं वर्तते। भाष्ये किं विचारितं वर्तते तस्मिन् विषये भाष्यकारः तावत् पूर्वं वार्तिकं प्रस्तौति त्यदादितः शेषे पुन्नपुंसकतो लिंगवचनानि इति तत्र वार्तिकम् तात्पर्यं किम् अर्थात् त्यदादितः यदा अन्यैः शब्दैः सह त्यदादीनामपि तत्र स्थितिर्भवति तदा त्यदादि शिष्यते किन्तु यत् परं भवति पुल्लिंगो वा भवति नपुंसकलिंगो वा भवति तस्यैव लिंगं तस्यैव संख्या च अवशिष्टस्य भवति एवमेव उच्यते सा च देवदत्तस्य इति तौ अत्र सा इति स्त्रीलिंगः शब्दः देवदत्त इति पुल्लिंगः शब्दः किन्तु परः कः भवति देवदत्तः कस्य सः पुल्लिंगः अतः अत्र तौ इति अवशिष्यते स च पुल्लिंगः भवति सा च कुंडे च तानि सा च कुंडे च तानि इत्यत्र सा इति शब्दः स्त्रीलिंगः अथ च तत्र कुंडे इति शब्दः भिन्नः किन्तु नपुंसकलिंगः द्विवचनान्तः आहत्य अत्र बहुवचनं भवति तेन तानि इति प्रयोगः भवति कुंड इति शब्दस्य लिंगं भवति तानि इत्यत्र एवं कृत्वा अत्र एतद् वाक्यं स्वीकरणीयम् सिद्धान्तकौमुद्याम् एतद् वार्तिकं तथैव लिखितं वर्तते अद्वन्द्व तत्पुरुष विशेषणानाम् इति अपरं वार्तिकं वर्तते अद्वन्द्व तत्पुरुष विशेषणानाम् इति वक्तव्यम् अर्थात् यत्र द्वन्द्वः नास्ति तत्पुरुषः नास्ति एवं भूताः ये विशेषण शब्दाः सन्ति तत्र एतस्य सूत्रस्य प्रयोगः न भवेत् अर्थात् द्वन्द्वे भवेत् तत्पुरुषे भवेत् यतोहि तत्र वर्तते परवल्लिंगं द्वन्द्व तत्पुरुषयोः इति सूत्रं वर्तते तो परवल्लिंगता वचनता केवलं द्वन्द्व विषये वर्तते तत्पुरुष विषये वर्तते अन्यत्र न वर्तते इति वक्तव्यम् तेन किं भवति स च कुक्कुटश्च सा च मयूरी च अत्र एकसे तत्र कुक्कुट मयूर्यौ ते एवं रूपेण अत्र एकशेषे सति ते इति स्वरूपं भवति इदम् एवमेव अर्धपिपल्याः इति तत् अर्धपिपली च सा इति अर्धपिपल्यौ ते एवं अत्र एक शेषः द्वन्द्व विषये एव परवल्लिंगस्य वचनस्य तत्र स्थितिः भवति अन्यत्र न भवति इत्यर्थः एतस्मिन् विषये शास्त्रकारः कथयति अयमपि योगः शक्यः अवक्तुम् अर्थात् भाष्यकारः एतस्य प्रत्याख्यानं विदधाति अयमपि योगः न करणीयः इत्यर्थः एतत् सूत्रं तत्र प्रत्याख्यातव्यम् इत्यर्थः कथम् अयं योगः न करणीयः अर्थात एतस्य ये विषयाः सन्ति तेषां तत्र सिद्धि कथं स्यात् यतोहि तत्र फलैक्ये प्रत्याख्यानं न तु फलभेदे इति नियमः वर्तते अत्रापि यदा एक शेषेण यथा कार्यं भवति तथा कार्यं केनापि अनेन शास्त्रेण स्यात् चेत् तर्हि एतस्य प्रत्याख्यानं भवितुमर्हति उच्यते त्यदादीनां सामान्यार्थत्वात्
त्यदादया कस्यचित् विशेषस्थस्य वाचकः न भवन्ति। फलतः तेषाम् एक शेषा स्वरूपाणां विशेष विभक्ति सूत्रेणैव संभवः, तत्र संभवः एक शेषः। अतः एतत् सूत्रं न करणीयम् इत्यर्थः। त्यदादीनां सामान्यम् अर्थः आतस्य सामान्यं देवदत्तेऽपि हि सः इत्येतद् भवति, यज्ञदत्तेऽपि भवति। यतो हि यदा सामान्य रूपेण तथा प्रयोगः भवति तो तत्पदवाच्यः देवदत्तो भवति, यज्ञदत्तो भवति। तर्हि सह च इति तौ स्वयमेव एतत् रूपं स्यात् रूपाणि विभक्तः सः तौ ते इत्यत्र भवति। तथैव अत्रापि स्यात्। किमर्थम् एतत् सूत्रं वर्तते? फलतः एतत् सूत्रं न करणीयम्। त्यदादीनां सामान्यर्थः शेषो भविष्यति। शेषो भविष्यति अर्थात् स्वरूपाणां विशेष विभक्तौ इति सूत्रेण एक शेषः भविष्यति। एतत् सूत्रं न करणीयम् इत्यर्थः। इदं तर्हि प्रयोजनं परस्य शेषं वक्ष्यामि। यतो हि परस्य शेषः भवतु अन्यस्य न भवति, एतदर्थम् एतत् सूत्रं स्यात्। तदा उच्यते परस्य चोभयवाचित्वात्। परस्य चोभयवाचित्वात् परस्य इति शब्दः उभयवाची भवति। उभयवाची भवति इत्यस्य किं तात्पर्यम्? अर्थात परस्य इत्यनेन तत्र लिंगस्यापि ग्रहणं भवति, वचनस्यापि ग्रहणं भवति, अथवा तत्र तत्पुरुष विषयेपि तत्र परस्य परवल्लिंगं द्वन्द्व तत्पुरुषम् इत्यत्र परिति शब्देन परिति व्यवस्था तत्पुरुषेऽपि वर्तते, द्वन्द्वेऽपि वर्तते इति परस्योभयवाचित्वम् इत्यस्य तात्पर्यं भवति। परस्यैव इत्यर्थः। तो आरम्भादिनापि परस्य उभयवाचित्वमेव अंगीकरणीयम्। अग्रे तत्र प्रत्याख्यान विषय कथयति पूर्वशेष दर्शनाच्च पूर्वस्य खल्वपि शेषो दृश्यते। यदा उच्यते परस्यार्थम् एतत् सूत्रं स्यात् तर्हि एवं नास्ति यत् परस्यैव शेषः भवति, पूर्वस्यापि शेषः दृश्यते लोके। यथा स च यश्च इति तौ आनय, एवमेव तत्र स च यश्च इति यौ आनय, एवं प्रयोगः दृश्यते। अर्थात परस्य एव शेषः न भवति, पूर्वस्यापि शेषः भवति। फलतः एतत् सूत्रम् अनावश्यकमेव। चेदुच्यते द्वन्द्ववारणार्थम् अत्र एक शेषः आरभ्यते, इदं तर्हि प्रयोजनं द्वन्द्वो मा भूत् इति। एतदपि नास्ति प्रयोजनम्। सामान्य विशेषवाचिनोश्च द्वन्द्वाभावात् सिद्धम्। यतो हि सामान्य विशेषवाचिनोः द्वन्द्वः न भवति। फलतः सामान्य विशेषवाचिनो द्वन्द्वः यदा न भवति तदा द्वन्द्व तत्र त्यदादयः शब्दाः सामान्यवाचिनः, देवदत्तादि शब्दाः विशेषवाचिनः। फलतः अत्र सामान्य विशेषयोः द्वन्द्वस्य प्राप्तिरेव नास्ति। तदा द्वन्द्व निषेधाय तत् एतत् सूत्रं भवति, एतदपि आवश्यकं नास्ति। फलतः इदं सूत्रं प्रत्याख्यातं भवति। इत्थमुच्यते सामान्य विशेषवाचिनोश्च द्वन्द्वाभावात् सिद्धम्। अग्रे कथयति यदि सामान्य विशेषवाचिनोर् द्वन्द्वो न भवति इत्युक्ते शूद्राभीरं गोबलिवरदं तृणोलपम् इत्यपि निषिध्यते। शूद्रः इति सामान्य शब्दः, आभीर इति विशेष शूद्रः, एवं गो इति सामान्यः शब्दः, बलिवर्दः इति विशेषः, एवं तृण इति सामान्य पदम्, उलपम इति विशेष तृण विशेषः। तो अत्र शूद्राभीरं गोबलिवर्दं तृणोपलम् अत्र द्वन्द्वः कथं भवति चेत् अत्र द्वन्द्वः भवति सामान्य विशेषवाचिनो, तर्हि तत्रापि भवितुमर्हति। यदा भवितुमर्हति द्वन्द्वः तस्य वारणाय तत्र एतत् सूत्रं तदादीनि सर्वैः नित्यम् इति तत्र आवश्यकं भवति। तदा उच्यते एवं नास्ति, नैष दोषः। इह तावत् शूद्राभीरमिति आभीरं जात्यन्तराणि। अर्थात
आभीर शब्दः तत्र तावत् तत्र जाति अन्यः जातिः भवति सा। शूद्र शब्दः तत्र अन्यस्याः जातेः बोधकः भवति। आभीर शब्दः अन्यस्याः जातेः बोधकः भवति। तत्र प्रदीपकारः इत्यस्मिन् विषये उक्तवान् ब्राह्मणात् उग्रकन्यायाम् आभीरो नाम जायते। अर्थात ब्राह्मणः पुरुषः भवति, उग्र जातेः कन्या भवति, तस्मात् अनयोः यः पुत्रः सः आभीरः कथ्यते। एवं महिषोग्रौ प्रजायेते विटशूद्रांगनयोर्नृपात्। एवमेव तत्र माहिष्य इत्यस्य उग्रस्य उत्पत्तिः तत्र या वैश्य जातेः या स्त्री तस्मात् उत्पन्नः नहीं तत्र तस्मात् उत्पन्नः ब्राह्मणात् यः सः माहिष्यः कथ्यते। एवं शूद्रा यदा स्त्री भवति, ब्राह्मणः पुरुषः भवति, तस्मात् उत्पन्नः यः सः उग्रः कथ्यते। एवं भूताः एताः जातयः तत्र वर्णसंकर जातयः वर्तन्ते। फलतः आभीरः जातिविशेषः, शूद्रः जातिविशेषः। तो तत्र अत्र सामान्य विशेषयोः अत्र द्वन्द्वः नास्ति। एवमेव गोबलिवर्द इत्यादि विषये वर्तते। तत्र प्रश्नः भवति गोबलिवर्दमिति तत्र गौः अपि एकः एव, किन्तु तत्र भिन्नत्वं भवति। गावः उत्कालितपुंस्काः वाहाय विक्रयाय च स्त्रिय एव अवशिष्यन्ते। अर्थात अत्र पुल्लिंगः यः गो शब्दः तत्र गौः इति पदेन अथवा गावः इति पदेन केषां ग्रहणः भवति? उत्कालितपुंस्काः, अर्थात येषां पुंस्त्वं निष्कासितम्। यतोहि येषां तत्र वाहाय प्रयोगः भवति लोके, तेषां नपुंसकत्वकरणं विधायैव तत्र वाहार्थं प्रयोगः भवति इति लोके अधुनापि दृश्यते। तो उत्कालित पुंस्काः गावाः वाहाय भवन्ति, विक्रयाय भवन्ति, तेषामपि विक्रयः अपि क्रियते। यदा स्वस्य कृते तत्र तेषाम् आवश्यकता नास्ति तदा ये तदर्थिनः सन्ति तो तेषां तत्र विक्रयणमपि भवति। फलतः स्त्रियः एव शिष्यन्ति। तत्र दुग्धार्थं तत्र गावः स्त्रियः एव शिष्यन्ते, तेषां तत्र पालनं तथा भवति। ततश्च गो शब्दः अत्र स्त्रीगवीणां वाचकः वर्तते। एवमेव तृणोपलम् इत्यादि विषये अपाम् उलपम् इति नामधेयम्। तृण शब्दः विशेष तत्र तृणस्य बोधकः। एवं जलस्य विषये उलपम् इति अर्थः शब्दस्य प्रयोगः भवति। फलतः अत्र तृण शब्दः अन्यस्य वाचकः, उल्पम शब्दः अन्यस्य वाचकः। अतः अत्र यः द्वन्द्वः सः सामान्य विशेषो द्वन्द्वः नास्ति, अपितु सामान्यस्य तत्र भिन्न भिन्नस्य एव तत्र अत्र द्वन्द्वः वर्तते। प्रश्नः भवति तर्हि एतदर्थम् अत्र एकशेषः रम्भणीयो वा तत्तर्हि वक्तव्यम् उच्यते न वक्तव्यम्। सामान्येन उक्तत्वात् विशेषस्य प्रयोगो न भविष्यति। यदा सामान्येनैव तत्र कथनं जातं तथा ज्ञानाय तत्र विशेषस्य प्रयोगो न भवति। सामान्येन उक्तत्वात् तस्यार्थस्य विशेषस्य प्रयोगेण न भवितव्यम्। किं कारणम्? उक्तार्थानां प्रयोगः। यदा सामान्येनैव सः अर्थः उक्तः पुनः तस्य बोधनाय विशेषस्य शब्दस्य प्रयोगः न भवति, कथम् उक्तार्थानां प्रयोगः इति नियमस्य सत्त्वात्। किन्तु उच्यते नहि तर्हि इदानीम् इदं भवति तं ब्राह्मणम् आनय गार्ग्यमिति।
तं ब्राह्मणम् आनय गार्ग्यम् इत्य प्रयोगः न भवति इत्यनेन गतत्वात् ब्राह्मण शब्दस्य प्रयोगः न प्राप्नोति। यतोहि तम् इति कथनेनैव तत्र बोधः भवति। तर्हि ब्राह्मण शब्दस्य गार्ग्य इति शब्दस्य प्रयोगस्य प्राप्तिः न स्यात्। यथा भवान् कथयति सामान्य उक्तत्वात् तस्यार्थस्य विशेषस्य प्रयोगो न भवति, तदा अत्र तम् आनय इति कृत्वा अत्र गार्ग्यस्य इति गार्ग्यम् इति शब्दस्य प्रयोगः न स्यात्। उच्यते भवति यदा नियोगः तस्यैव आनयन भवति, अर्थात् सामान्योपक्रमे विशेषाविधानं भवति, किन्तु यदा तत्र विशेषः अवगमः भवति तदर्थं तत्र साम विशेष शब्दस्य प्रयोगः भवति। सामान्य विशेषवाचिनो उभयोः प्रयोग वैर्थ्यं स्यात् इत्थं क्रियमाणे, तस्मात् सामान्योपक्रमे विशेषस्यापि विधानं भवति इति भाष्यकारः व्याख्याति। अत्र पुनः तत्र एतस्य विषये विचारः भवति। एवं तर्हि येनैव खल्वपि हेतुना एतद्वाक्यं भवति तं ब्राह्मणम् आनय गार्ग्यमिति तेनैव हेतुना वृत्तिरपि प्राप्नोति। अर्थात् तं येन हेतुना अर्थात् विशेषस्य अवगमनाय यथा गार्ग्यमिति शब्दस्य प्रयोगः क्रियते, तं ब्राह्मणम् आनय इति कृत्वा तत्रापि गार्ग्य इति शब्दस्य विशेष रूपेण प्रयोगः भवति। तथैव अत्रापि एकेनैव शब्देन बहूनां बोधनाय अत्र वृत्तिरपि आश्रयणीया भवति। फलतः तदर्थम् अत्र एकशेषवृत्तिः अत्र आश्रयणीया इति तात्पर्यम्। तो तथा यतोहि तथा विधे विषये अयं तत्र वाचनिकः भवति। सूत्रमेतत् वाचनिकस्य एतत्सत्त्वात् अत्र एकशेषो भवति, द्वन्द्वस्य निषेधो भवति। फलतः अत्र एकशेषः स्वीकरणीयः। यद्यपि एते आचार्याः कथयन्ति यत् तं ब्राह्मणाय गार्ग्यम् इति हेतुना वृत्तिरूप तस्मात् सामान्य हेतु विशेषवाचिनोः द्वन्द्वः न भवति इत्येव भवति, तथैव अत्र एकशेषो न भवति इति वक्तुं शक्यते। तथापि यथा पूर्वम् उक्तम् अस्माभिः यत् व्यवहारे केवलं तत्र सामान्येन रूपेण यथा कश्चन हेतुविशेषः कश्चन वृद्धः किमपि शास्त्रविशेषो वा न भवति कश्चन, तर्हि तत्र व्यवहारोऽपि तत्र नियन्त्रितः न भवति, अनियन्त्रितः समाजः भवति इति कृत्वा शास्त्रेऽपि शास्त्रमपि तथैव व्यवहारनियन्त्रणाय अत्र आवश्यकं भवति इति कृत्वा एतत् सूत्रम् आवश्यकं जायते। अग्रे सूत्रं वर्तते ग्राम्य पशुसङ्घेष्वतरुणेषु स्त्री, अर्थात ग्राम्याणां पशूनां संघाः ग्राम्य पशुसंघाः एतेषु सह विवक्षायां स्त्री शिष्यते। अत्र पुमान् स्त्रिया इति सूत्रेण कार्यं न भवितुमर्हति। कथं? तत्र पुमान् स्त्रिया इति सूत्रेण पुमान् शिष्यते, अत्र स्त्री शिष्यते। तत्रापि अतरुणेषु, तरुण विषये तस्य सूत्रस्य प्रवृत्तिर्न भवति, वृद्ध विषये इत्यस्य तत्र प्रवृत्तिः भवति। किन्तु भाष्यकारः कथयति अयमपि योगः शक्यो अवक्तुम्, अर्थात् एतस्यापि सूत्रस्य प्रयोगः न करणीयः। किमर्थम्? गावः इमाः चरन्ति अजाः इमाः चरन्ति इति प्रयोगः भवति। गावः इमाः चरन्ति अजाः इमाः चरन्ति। अत्र एतदर्थं गवां संघः अजानां संघः, अत्र स्वयमेव अत्र गावः इमाः चरन्ति अजाः इमाः चरन्ति इति प्रयोगः कथं भविष्यति यदा तत्र एकशेषः न स्यात्? तदा उच्यते गावः उत्कालित पुंस्काः वाहाय विक्रयाय च भवन्ति, स्त्रियः एव अवशिष्यन्ति इति कृत्वा स्त्रियः स्वयमेव एकस्य तत्र शेषः स्यात्। एतदर्थं शास्त्रम् आवश्यकं नास्ति। इदं तर्हि प्रयोजनं ग्राम्येषु इति वक्ष्यामीति। यदा ग्रामेषु उच्यते इयमाभूत् न्यङ्गवः इमे सूकराः इति, तत्र न्यङ्गवः इमे सूराः, तत्र न्यङ्गवः इमे सूराः इति कृत्वा अत्र आरण्याः एव रूपेण तत्र ज्ञानं स्यात्।
कः पुनः अर्हति अग्राम्याणां पुंसः उत्कीलयितुं ये गृहीतुम् अशक्याः कुत एव बाहाय च विक्राय च। यतो हि ग्राम्याणां पशूनामेव तत्र नियमनं कथञ्चित् भवितुमर्हति। ये अग्राम्याः सन्ति तेषां तत्र उत्कीलनादिकं न भवितुमर्हति। कः पुनः अर्हति अग्राम्याणां तत्र पशूनां तत्र उत्कीलयितुम् एवं भूतः कश्चन पुरुषः कः वर्तते यः तान् उत्कीलयितुं समर्थः स्यात्। कथं? ये ग्रहीतुम् अशक्याः, येषां ग्रहणमेव न भवितुमर्हति। यदा ग्रहणं न भवितुमर्हति तथा कथं बाहाय विक्राय च तेषां प्रयोगः स्यात्। अतः एतत् प्रयोजनं न भवितुमर्हति। उच्यते तर्हि इदं तर्हि प्रयोजनं पशुषु इति वक्ष्यामि। अर्थात् पशु विषये एतत् प्रयोजनं वर्तते, येन अत्र न भवति ब्राह्मणा इमे वृषला इमे। अत्र एक शेषः स्त्रीणां न भवतु। अत्र पुनः उच्यते एतस्य विषये कः पुनः अर्हति अपशूनां पुंसः उत्कीलयितुं ये अशक्या वाहाय च विक्रयाय च। अत्रापि भूताः पशवः ये तत्र अग्राम्याः सन्ति तेषां कः पुनः अर्हति अपशूनाम् अर्थात पशु भिन्नानां तत्र उत्कीलयितुं कश्चन समर्थः न भवति। पशु भिन्ना के मानवाः, तो मानवानां उत्कीलयितुं कश्चन समर्थः न भवति। यतो हि न कश्चन पुरुषः एव भूतः आत्मानम् उत्कीलयितुं वाञ्छति, फलतः तेषाम् उत्कीलनं न भवितुमर्हति। अतः शक्या बाह्य च विक्रयोपि आदिकार्यं न भवितुमर्हति। फलतः अत्रापि एतस्य प्रयोजनं न सिद्ध्यति। इदं तर्हि प्रयोजनं संघेषु इति वक्ष्यामि। संघेषु अर्थात् समुदाये तत्र ग्राम पशुसंघाः ये सन्ति एतेषां विवक्षायां विस्तरीष्यते इति वक्तुं शक्यते। इयमाभूत् एतौ गावौ चरतः। अत्र पुल्लिङ्गः अत्र गौ वर्तते। अत्र स्त्रियः शेषः न भवेत्। उच्यते कः पुनः अर्हते निर्ज्ञाते अर्थे अन्यथा प्रयुक्तो। अर्थात यह अर्थ निर्ज्ञातः वर्तते निशेषेण कः पुनः अर्हते निर्ज्ञाते अर्थे अन्यथा प्रयुक्तो। या शब्दः सम्यक् रूपेण ज्ञातः वर्तते तस्मिन् तत्र तस्य शब्दस्य प्रयोग विषये कश्चन भिन्नार्थे प्रयोगः कर्तुं नार्हति इत्यर्थः। अतः स्वयमेव तादृशः प्रयोगः भवति। इदं तर्हि प्रयोजनम् अतरुणेषु इति वक्ष्यामि। अतरुणेषु इति भवति। इह मा भूत् उरणका इमे वर्करा इमे। तो उरणका इति यो विशेष विषये एतस्य प्रयोगः भवति। एवं तत्र अजानां तत्र युवानाम् अजानां कृते वर्करा इति प्रयोगः भवति। तो उरणका इमे वर्करा इमे अत्र तथा न भवेत्। अत्रापि तथैव प्रश्नः भवति कः पुनः अर्हति तरुणानां पुंसः उत्कीलयितुं ये अशक्या वाहाय विक्रयाय च। फलतः अयमपि प्रयोगः केवलं पशुषु एव स्वयं भवति। तत्र स्त्रियः एव तत्र स्त्रीणामेव तत्र शेषत्वं भवति इति कृत्वा स्वयमेव तेषाम् एक शेषः स्यात्। एतत् सूत्रम् अनावश्यकं भवति। अनेक शफेषु इति वक्तव्यम्। इयमाभूत् अश्वाश्चरन्ति गर्दभाश्चरन्ति ग्राम्य पशु। अत्र अनेक शफेषु इति विषये अत्र स्वीकृतवान् भाष्यकार मन्ये। अर्थात अनेक शफेषु पशुषु विषये एव अत्र अयं प्रयोगः स्यात्। तो इत्थम् एतस्य सूत्रस्य व्याख्यानम् अत्र भगवता भाष्यकारेण कथितम्। अनेक शफेषु इति विषये उष्ट्राणां तु आरण्यकत्वात् स्त्रीशेषाभावः। उष्ट्राणां तत्र आरण्यकत्वात् तेषां स्त्रीशेषः न भवति।
तत्र अनेन प्रकरण प्रयोगसनीयत्वात् जाति क्वचित आश्रयलिंगेन स्त्रीत्वेन विदिश्यते क्वचित पुंस्त्वेन इति शेष भवति। एवं रूपेण एतस्य व्याख्यानं भगवता भाष्यकारेण तस्य च भाष्यस्य च व्याख्यानं महोपाध्यायेन तत्र प्रदीपकारेण उद्योतकारेण च कृतम्। इत्थम् अयं द्वितीयः पादः प्रथमाध्यायस्य अत्र परिपूर्णतां गच्छति। आगामिदिने पुनः अग्रे पाठः एतस्य भविष्यति। अतः अत्रैव सर्वान् प्रणम्य अद्य विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।